श्री शिवस्तोत्र कपरदिनं त्वां परतः परस्ताद् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्ताद् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं
कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं
तद्ब्रह्म पारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं
तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा
लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये
अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपरदिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं
यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्म पारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये। अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्म पारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति। यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्म पारं भवतः स्वरूपं। न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्म पारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये। यद्देवदेवादिभिरता विदेहं स ब्रह्म विज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्म पारं प्रणतोऽस्मि नित्यं। यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं। व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि। कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्म पारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्म पारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं। यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्म पारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये। अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्म पारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति। यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्म पारं भवतः स्वरूपं। न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्म पारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये। यद्देवदेवादिभिरता विदेहं स ब्रह्म विज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्म पारं प्रणतोऽस्मि नित्यं। यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं। व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि। कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्म पारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं
सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्तात् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं
त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्ताद् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिवि स्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये नयतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि
कपर्दिनं त्वां परतः परस्ताद् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि कपर्दिनं त्वां परतः परस्ताद् गोप्तारमेकं पुरुषं पुराणं व्रजामि योगेश्वरमीशितारम् आदित्यमग्निं कपिलाधिरूढं त्वां ब्रह्मपारं हृदि सन्निविष्टं हिरण्मयं योगिनमादिमन्तं व्रजामि रुद्रं शरणं दिविस्थं महामुनिं ब्रह्ममयं पवित्रं सहस्रपादाक्षिशिरोभियुक्तं सहस्रबाहुं तमसः परस्तात् त्वां ब्रह्मपारं प्रणमामि शम्भुं हिरण्यगर्भाधिपतिं त्रिनेत्रं यतः प्रसूतिर्जगतो विनाशो येनावृतं सर्वमिदं शिवेन तं ब्रह्मपारं भगवन्तमीशं प्रणम्य नित्यं शरणं प्रपद्ये अलिङ्गमालोकविहीनरूपं स्वयं प्रभुं चित्पतिमेकरुद्रं तं ब्रह्मपारं परमेश्वरं त्वां नमस्करिष्ये न यतोऽन्यदस्ति यं योगिनस्त्यक्तसबीजयोगा लब्ध्वा समाधिं परमात्मभूताः पश्यन्ति देवं प्रणतोऽस्मि नित्यं तं ब्रह्मपारं भवतः स्वरूपं न यत्र नामानि विशेषतृप्तिर्न सन्दृशे तिष्ठति यत्स्वरूपं तं ब्रह्मपारं प्रणतोऽस्मि नित्यं स्वयंभुवं त्वां शरणं प्रपद्ये यद्देवदेवादिभिरता विदेहं स ब्रह्मविज्ञानमभेदमेकं पश्यन्त्यनेकं भवतः स्वरूपं तद्ब्रह्मपारं प्रणतोऽस्मि नित्यं यतः प्रधानं पुरुषः पुराणो विवर्तते यं प्रणमन्ति देवाः नमामि तं ज्योतिषि सन्निविष्टं कालं बृहन्तं भवतः स्वरूपं
व्रजामि नित्यं शरणं गुहेशं स्थाणुं प्रपद्ये गिरिशं पुराणं शिवं प्रपद्ये हरमिन्दुमौलिं पिनाकिनं त्वां शरणं व्रजामि।